भगवान श्री हरि विष्णु की अनंत ऊर्जा से भरा यह मंत्र ब्रह्मांड की वो मास्टर की है जो आपके जीवन में सफलता के उन द्वारों को भी खोल देगा जिन्हें आप बंद मान चुके हैं। भक्तों, क्या आपको भी लगता है कि आपकी तरक्की के पहिए जाम हो गए हैं? यानी जैसे कोई पुरानी चाबी जंग खाकर ताले में फंस जाती है, वैसे ही आपकी मेहनत और किस्मत का तालमेल नहीं बैठ पा रहा है। तो आज विष्णु जी का यह गुप्त मंत्र आपके जीवन के लिए सफलता की मास्टर चाबी साबित होगा भक्तों, क्योंकि जब जगत के आधार नारायण अपनी कृपा करते हैं तो फूटी किस्मत भी सुदर्शन की चमक से रोशन हो जाती है। यह मंत्र इतना प्रभावशाली है कि जैसे ही आप यह मंत्र बजाकर रखते हैं, आपको 3 लाभ तुरंत महसूस होने लगता है। पहला, मन की चिंता और तनाव विदा हो जाता है। दूसरा, आपके काम धंधे में आई रुकावटें सुदर्शन चक्र की गति से कटने लगती है। और तीसरा, घर में सकारात्मक ऊर्जा और धन का आगमन शुरू हो जाता है। क्योंकि यह कोई मामूली मंत्र नहीं है भक्तों, यह भाग्य को अनलॉक करने वाला सबसे बड़ा डिवाइन एक्सेस कोड है। इसे सुनने मात्र से ही आपके जीवन का अवसाद और कंगाली का जाल विष्णु जी की कौमोद की गदा के प्रहार से विखंडित हो जाएगा और वैकुंठ की अक्षय साफल्य विभूति आपके घर में वायु के वेग से प्रवेश करने लगेगी। अगर आप भी चाहते हैं कि आपका कर्म यंत्र अमोघ सत्य के प्रकाश से प्रदीप्त हो जाए और आपके भाग्य पटल पर स्वर्ण अक्षरों में राजयोग लिख दिया जाए, तो आप योगेश्वर भगवान विष्णु का ध्यान करें और इस मंत्र पाठ को क्रम संख्या के अनुसार पूरा 108 बार भक्ति भाव से श्रवण करें। पाठ शुरू होते ही चक्र का भ्रमण आपके कलयुगी अवरोधों को जड़ से मिटा देगा और आपके घर में कनक वृष्टि यानी सुख संपत्ति की बारिश होने लगेगी। ओम नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थिताम सकल अवसादाम पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठ वासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिम मम हस्ते वायु वेगेन अर्पय अर्पय निखिल सिद्धि बाधाम कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ओम नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थिताम सकल अवसादाम पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठ वासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिम मम हस्ते वायु वेगेन अर्पय अर्पय निखिल सिद्धि बाधाम कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ओम नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थिताम सकल अवसादाम पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठ वासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिम मम हस्ते वायु वेगेन अर्पय अर्पय निखिल सिद्धि बाधाम कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ओम नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थिताम सकल अवसादाम पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठ वासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिम मम हस्ते वायु वेगेन अर्पय अर्पय निखिल सिद्धि बाधाम कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधं चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तं कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधं चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तं कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधं चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तं कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधं चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तं कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधं चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तं कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। काल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो। मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय। वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय। निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय। श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो। मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय। वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय। निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय। श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो। मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय। वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय। निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय। श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो। मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय। वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय। निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय। श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो। मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय। वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय। निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय। श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय। दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय। अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीतांबर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुंठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखंडय विखंडय श्री विजयाधारम कनक वृष्टिया मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय। संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सद विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योग्येश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटयो विपाटयो मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावयो विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल। कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। ॐ नमो विश्वरूपाय जगदाधाराय मम भाग्यद्वारं सुदर्शन प्रभया सध विपाटय विपाटय मम जीवने स्थितां सकल अवसादां पीताम्बर शक्त्या तत्क्षणं विद्रावय विद्रावय वैकुण्ठवासाय श्रीपति नारायणाय अक्षय साफल्य विभूतिं मम हस्ते वायुवेगेन अर्पय अर्पय निखिल सिद्धि बाधां कौमोदकी शक्त्या विखण्डय विखण्डय श्री विजयाधारं कनक वृष्ट्या मम गृहे संचय संचय कलिकाल अवरोधम चक्र भ्रमणेन सदा निवारय निवारय दिव्य राज्य योगम मम भाग्य पटले स्वर्ण वर्ण है विलेखय विलेखय अजीत पुरुषाय योगेश्वर तेजसे मम कर्म यंत्रम अमोघ सत्येन सदा प्रदीप्तम कुरु सर्व सिद्धि लब्धये प्रदाय स्वाहा। अगर आप चाहते हैं कि नारायण की यह मास्टर की आपके जीवन की हर मुश्किल को सदा के लिए हल कर दे, तो आप अपना कर्म सही रखें और इस मंत्र पाठ को कम से कम 21 दिनों तक रोज एक बार नियम से पूरा जरूर सुनें। वीडियो को लाइक करें और उन सबको शेयर करें जो सफलता की तलाश में भटक रहे हैं। अगर आप आज पहली बार हमारे इस भक्ति दरबार में आए हैं तो चैनल को सब्सक्राइब जरूर करें। पूरा अटूट विश्वास रखें, विष्णु जी की कृपा आपके जीवन को ऐश्वर्य से भर देगी और सफलता का हर द्वार खोल देगी भक्तों।